श्री बटुक भैरव ब्रह्म कवचम। श्री गणेशाय नमः। श्री उमा महेश्वराय नमः। श्री गुरुवे नमः। श्री भैरवाय नमः। श्री देव्य उवाच भगवन् सर्ववेता त्वं देवानां प्रीतिदायकम् भैरवं कवचं ब्रूहि यदि चास्ति कृपा मयि प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्या वचः श्रुत्वा प्रहस्याति स्वयं प्रभु उवाच वचनं तत्र देवदेवो महेश्वर। ईश्वर उवाच बाटुकं कवचं दिव्यं शृणुमत् प्राणवल्लभे चण्डिका तंत्र सर्वस्वं बटुकस्य विशेषतः तत्र मन्त्राद्यक्षरं तु वासुदेव स्वरूपकं शङ्खवर्णद्वयो ब्रह्मा बटुकश्चन्द्रशेखरा आपदुद्धारणो देवो भैरवः परिकीर्तितः प्रवक्ष्यामि समासेन चतुर्वर्ग प्रसिद्धये प्रणवः कामदं विद्या लज्जा बीजं च सिद्धिदम् बटुकायेति विज्ञेयं महापातकनाशनम् आपदुद्धारणार्येति त्वापादुद्धारणं निनाम कुरुद्वयं महेशानि मोहने परिकीर्तितम् बटुकाय महेशानि स्तंभने परिकीर्तितम् लज्जा बीजं तथा विद्यां मुक्तिदं परिकीर्तितम् द्वाविंशत्यक्षरो मन्त्रः क्रमेण जगदीश्वरी। ओम ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। इसका जप कवच से पहले और बाद में 11 या 21 बार करना चाहिए। ओम अस्य बटुक भैरव ब्रह्म कवचस्य भैरव ऋषि अनुष्टुप छंदः श्री बटुक भैरवो देवता मम श्री बटुक भैरव प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ पाठः ओम पातु नित्यं शिरसि पातु ह्रीं कंठदेशके बटुकाय पातु नाभो चापुदुद्धारणाय च कुरुद्वयं लिंगमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च षडङ्ग सहितो देवो नित्यं रक्षति भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गमं सर्वदा। ॐ ह्रीं पादो महाकाल पातु वीरासनो हृदि। ॐ ह्रीं कालः शिरः पातु कंठदेशे तु भैरवः। गणराट पातु जिह्वायाम् अष्टाभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्यमूले भैरवी सहितस्तथा। ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गमं सर्वदा। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चंडिका। आसितांगः शिरः पातु ललाटं रुरु भैरवा।
ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयो। ॐ ह्रीं प्राणापानौ समानं च उदानं व्यानमेव च रक्षतु द्वारमूले दश दिक्षु समन्ततः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गलज्जाबीजं माभये। इति श्रीब्रह्मकवचं भैरवस्य कीर्तितम्। चतुर्वर्गप्रदं नित्यं स्वयं देव प्रकाशितं। यः पठेत् शृणुया नित्यं धारयेत् कवचोत्तमं। सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन् मन्मुखोदितं। कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्ये अग्निमध्ये वा दुर्ग्रहे शत्रुसङ्कटे कवच स्मरणाद्येभिः सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा कवचं पूजयेद्यदि कामतुल्यस्तु नारीणां रिपूणां च यमोपमः। तस्य पादं भुजद्वन्द्वं राज्ञां मुकुटभूषणं। तस्य भूतिं विलोक्य वीरोऽपि तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्संशयः। इदं कवचं ज्ञात्वा यो जपेद्वटुकं नरः न चाप्नोति फलं तस्य परं नरकमाप्नुयात्। मन्वन्तरत्रयं स्थित्वा धीर्यज्ञोनिषु जायते। इहलोके महारोगी दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्री भवेञ्जं। ध्येयं पुत्राय शिष्याय शान्ताय प्रियवादिने कार्पण्यरहितायालं बटुकभक्तिरताय च। यो परागे प्रदाता वै तस्य स्यादति स्वत्वरम्। आयुर्विद्या यशो धर्मं बलं चैव न संशयः। इति ते कथितं देवी गोपनीयं स्वयनिवत्। इति श्रीरुद्रयामलोक्तं श्रीबटुकभैरव ब्रह्मकवचं सम्पूर्णम्।